श्रीगुरुभ्यो नमः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। राधा माधव आदर्श संस्कृत महाविद्यालये योगसूत्राणाम् उपरि या व्याख्यानमाला चलति तत्र वयं स्मः। गतकक्षायां किं जातं, कः भागः पठितः इत्येतत् एकवारम् अनूद्य अहम् अग्रिमभागं वदिष्यामि। पूर्वस्मिन् व्याख्याने तावत् ईश्वरस्य स्वरूपविचारः कृतः। क्लेशकर्म विपाकाशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः इति। ततः ईश्वरप्रणिधानस्यापि विषये अस्माभिः चिन्तितम्। अद्य वयं नूतनतया अन्तरायान् पश्यामः। समाधौ ये च अन्तरायाः भवन्ति तेषां विषये इतः परं पश्यामः। गतव्याख्याने अन्तिमं सूत्रं व्याख्यातं ततः प्रत्यक्चेतनाधिगमोऽप्यन्तराया भावश्च इति। तस्मिन् सूत्रे चित्तस्य एकाग्रतायाः सम्पादनोत्तरं चित्तस्य प्रत्यक्चेतनतायाः अधिगमः भवति। यदा प्रत्यक्चेतनाधिगमो भवति तदानीम् एव अन्तरायाः नश्यन्ति इत्ययं विचारः गतसूत्रे अस्माभिः पठितः। तर्हि केते अन्तरायाः भवन्ति इत्यादि विचारान् पश्यामः। तदर्थम् अग्रिमं सूत्रं वर्तते व्याधिस्त्यान संशय प्रमादालस्याविरति भ्रान्तिदर्शनालब्धभूमिकत्व अनवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः इति। अन्तरायाः नाम विघ्नाः इत्यर्थः। एते चित्तविक्षेपाः अत्र विघ्नाः भवन्ति। योगात् चित्तं विक्षिपन्ति ये ते चित्तविक्षेपाः। केते चित्तविक्षेपाः अन्तरायाः इत्युक्ते अत्र सूत्रे उक्तं व्याधिः, स्त्यानं, संशयः, प्रमादः, आलस्यम्, अविरतिः, भ्रान्तिदर्शनम्, अलब्धभूमिकत्वम्, अनवस्थितत्वं चेति नव अत्र अन्तरायाः कथिताः। नव अत्र चित्तविक्षेपाः अन्तरायाः कथिताः। तत्र व्याधिः इति यः विघ्नः सः शारीरकः भवति, अन्ये सर्वेपि मानसिकाः भवन्ति इत्ययं विशेषः। तत्र व्याधिः नाम कः इत्युक्ते वातपित्तश्लेष्मणां वैषम्यम् अथवा अन्नरसस्य अथवा इन्द्रियाणां वा वैषम्यम् एव व्याधिः इति कथ्यते। स्त्यानं नाम चित्तस्य लघुरूपेण सात्विकांशः यदा भवति तदानीं विद्यमानः विक्षेपः, चित्तस्य विक्षेपः एव स्त्यानम् इति कथ्यते। अस्मिन् चित्तविक्षेपे कर्म कर्तुं न शक्यते इत्ययं विषयः अस्ति। अनन्तरं संशयः। संशयस्तु प्रसिद्धः एव। एकस्मिन् ज्ञाने उभयकोटिकं ज्ञानं यदा भवति तदानीं संशयः। उदाहरणार्थं रज्जुः वा सर्पो वा इत्याकारकः भवति संशयः। तदनन्तरं विद्यते प्रमादः। प्रमादो नाम योगाङ्गानाम् अनुष्ठानं कर्तव्यं सः अभ्यासः इति कथ्यते। यदा तु योगाङ्गानाम् अनुष्ठानं न क्रियते तदानीं प्रमादो जायते। तर्हि प्रमादो नाम योगाङ्ग अननुष्ठानम् एव प्रमादः। आलस्यं चित्तस्य गुरुत्वादप्रवृत्तिः। गुरुत्वादित्युक्ते तमसः आधिक्यं यदा भवति चित्तस्य तदानीं यत् चित्तस्य व्यापारः सः एव आलस्यम् इति कथ्यते।
अयमपि एकः चित्तविक्षेपः। ततः अनन्तरम् अविरतिः। अविरतिः नाम विषयेषु तृष्णा, इच्छा। तृष्णा इत्युक्ते इच्छा। तर्हि विषयेषु इच्छा या भवति सा एव अविरतिः इति पदेन कथ्यते। ततः भ्रान्तिदर्शनम्। भ्रान्तिदर्शनं नाम विपर्ययः एव भ्रान्तिदर्शनम्। अर्थात् रज्जौ सर्पः इत्येव यदि रज्जुं सर्पत्वेन एव यदा वयं गृह्णीमः तदा सः भवति विपर्ययः अथवा भ्रान्तिदर्शनम्। तदनन्तरं विद्यते अलब्धभूमिकत्वम्। अर्थात् समाधेः या भूमिः तस्याः भूमेः अलाभः, अप्राप्तिः एव अलब्धभूमिकत्वम् इति। अत्र समाधेः भूमयः मधुमत्यादयः वर्तन्ते, ते च अग्रे वक्ष्यन्ते। अधुना तु अलब्धभूमिकत्वं नाम समाधिभूमेः अलाभः इत्येतावदलम्। अनन्तरं विद्यते अनवस्थितत्वम्। अनवस्थितत्वं नाम लब्धायां भूमौ समाधेः भूमयः सन्ति मधुमत्यादयः, तासु एकां भूमिं लब्ध्वापि चित्तस्य अस्थिरत्वम् एव अनवस्थितत्वम् इत्यनेन कथ्यते। तर्हि एवं रूपेण ये चित्तविक्षेपाः अन्तरायाः सन्ति ते अत्र समाधिं प्राप्तुं न सहकुर्वन्ति। एतादृशाः चित्तविक्षेपाः केवलं समाधिं न घातयन्ति अपितु दुःखादीनपि कुर्वन्ति इति अग्रिमसूत्रेण अस्माभिः ज्ञातुं शक्यते। ततः वर्तते अग्रिमं सूत्रं दुःखदौर्मनस्याङ्गमे जयत्व श्वास प्रश्वासः विक्षेपसः भुवः इति। अर्थात् एते ये चित्तविक्षेपाः अन्तरायाः कथिताः ते केवलं योगनाशकाः न अपितु दुःखादीनपि नाशयन्ति, दुःखादीनपि कुर्वन्ति इति। तर्हि दुःखं कुर्वन्ति। दुःखं तु त्रिविधं भवति, आदिभौतिकम्, आधिदैविकम्, आध्यात्मिकम् इति। आध्यात्मिकं नाम ज्वरादयः, अनन्तरम् आधिदैविकं नाम ग्रहपीडादिजं दुःखम् आदिदैविकं भवति। अनन्तरं व्याघ्रादिजन्यं दुःखं तु आदिभौतिकं भवति। एवं रूपेण त्रिविधं दुःखं यद्भवति तदपि एतेभ्यः विक्षेपेभ्यः भवति इति कथयन्ति। अनन्तरं दौर्मनस्यं। दौर्मनस्यं नाम इच्छा विघातः एव दौर्मनस्यं। कदाचित् मम इच्छा जाता समीचीनम् एकं कार् स्वीकुर्याम् इति, परन्तु येन केनचित् कारणेन धनं नास्ति इति वा येन केनचित् कारणेन तस्याः इच्छायाः अभावः जातः, विघातो जातः चेत् तदानीं मनसि यः क्षोभः जायते सः एव क्षोभः दौर्मनस्यम् इति कथ्यते। तर्हि एते चित्तविक्षेपाः दौर्मनस्यम् अपि जनयन्ति, एतादृशं दौर्मनस्यम् अपि जनयन्ति। तदनन्तरम् अङ्गमेजयत्वम्। अङ्गमेजयतः भावः अङ्गमेजयत्वम् इति कथ्यते। अर्थात् अङ्गानां कम्पनम् इत्यर्थः। एतैः चित्तविक्षेपैः अङ्गानां कम्पनमपि भवति इति। अनन्तरं श्वासप्रश्वासाः। अत्र समाधेः रेचकविरोधी भवति श्वासः। अर्थात् इच्छया श्वासोच्छ्वासः क्रियते चेत् सः समाधि अङ्गरूपः एव भवति। यदा तु अनिच्छतः एव इच्छापूर्वकः न भवति अपितु अनिच्छापूर्वकः एव प्राणस्य बाह्यं वायुं वयं यदा स्वीकुर्मः, अनिच्छापूर्वकेण एव स्वीकुर्मः, तदानीं सः भवति श्वासः। अर्थात् समाधेः विरोधी रूपः सः भवति। एवमेव वायोः बहिर्गमनं कुर्मः तदपि यदि अनिच्छापूर्वकं भवति तर्हि सः प्रश्वासः इति कथ्यते। सः पूरकविरोधी भवति, सोऽपि समाधेः विरोधी एव भवति। एवं एते चित्तविक्षेपाः ये कथिताः ते दुःखं, दौर्मनस्यम्, अङ्गमेजयत्वं, श्वासं प्रश्वासं च
उद्भावयन्ति इति अनेन सूत्रेण अस्माभिः ज्ञातम्। इतोपि अग्रिमसूत्रेण किं कथ्यते इत्युक्ते एतेषां सर्वेषां चित्तविक्षेपाणाम् अभावः कथं भवति इति तदेकं पूर्वमपि कथितं तदेव हि पुनः उक्त्वा उपसंहरति। ईश्वरप्रणिधानेन एतेषां सर्वेषामपि चित्तविक्षेपाणाम् अभावः भविष्यति इति उपसंहरति अनेन सूत्रेण तत्प्रतिषेधार्थम् एकतत्वाभ्यासः इति। अर्थात तत्प्रतिषेधः चित्तविक्षेपाणां नाशार्थं किं कर्तव्यम् एकतत्वस्य ईश्वरस्य अभ्यासः कर्तव्यः, ध्यानं कर्तव्यम् इत्याशयः। पूर्वमपि कथितं प्रणिधानम् इति, ईश्वरस्य प्रणिधानं कर्तव्यम् इति, तदेव हि कर्तव्यम्। तर्हि ईश्वर प्रणिधानेन एतेषां चित्तविक्षेपाणाम् अभावो जायते इत्यर्थः आगतः। एवं चित्तस्य असूयादयः ये दोषाः भवन्ति तेषां दोषाणां निवारणार्थम् एकः उपायः अपि अग्रिमसूत्रेण कथ्यते। मैत्री करुणा मुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम् इति। कदा चित्तप्रसादः भवति इत्युक्ते कदा वा असूयादि रूपाः दोषाः चित्तस्य भवन्ति, कदा वा एतादृश दोषाः चित्तस्य निरसन्ति इत्युक्ते तदानीम् एकः उपायः अनेन सूत्रेण भण्यते। मैत्री करुणा मुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम् इति। अर्थात सुखेषु प्राणिषु येषु प्राणिषु सुखं वर्तते तत्र अस्माभिः कीदृशी भावना कर्तव्या इत्युक्ते मैत्री भावः कर्तव्यः। यदा जनाः सुखिनः भवन्ति तेषु जनेषु अस्माभिः यदि मैत्री भावः क्रियते तर्हि अस्माकं चित्तप्रसादो जायते। एवं यथाक्रमम् अन्वयः कर्तव्यः अस्ति। यदा येषु च जनेषु दुःखमेव वर्तते अथवा ये च जनाः दुःखिनः एव वर्तन्ते तेषु जनेषु किं कर्तव्यं, कीदृशभावः कर्तव्यः इत्युक्ते करुणाभावः कर्तव्यः। तदा चित्तप्रसादो जायते। एवं पुण्यभाक् यः वर्तते अथवा पुण्यभाजः ये वर्तन्ते तेषु जनेषु मुदितम् अर्थात किं संतोषः कर्तव्यः, हर्षं कर्तव्यं, तदानीं चित्तप्रसादो जायते। एवं अपुण्यभाजः ये वर्तन्ते जनाः तेषु उपेक्षा कर्तव्या। उपेक्षा इत्यस्य तेषां जनानां स्वीकरणमपि न, तेषां जनानां निराकरणमपि न, तादृशः भावः अयं वर्तते उपेक्षा इति। यदा उपेक्षा क्रियते भाक्षु जनेषु तदानीं चित्तप्रसादो जायते। एवं यथाक्रमम् अन्वयं कृत्वा अस्माभिः अस्य सूत्रस्य समन्वयः कर्तव्यः अस्ति। मैत्री करुणा मुदित उपेक्षाणां सुख दुःख पुण्य अपुण्य विषयाणां भावनातः चित्तप्रसादनम् इति। तर्हि एवं रूपेण यदा भावनां वयं कुर्मः तदानीं चित्तप्रसादो जायते इत्ययं विषयः अनेन सूत्रेण प्राप्तः। एवं चित्तप्रसादः यदा भवति तदानीम् असूयादिदोषाणां निराकरणं भवति। यदा असूयादिदोषाः नश्यन्ति ततः अनन्तरं चित्तैकाग्रता भवति। चित्तैकाग्रतायाः अनन्तरं चित्तस्य प्रत्यक्चेतनताधिगमः भवति। प्रत्यक्चेतनाधिगमः यदा भवति तदानीं चित्तविक्षेपाणां नाशः भवति। चित्तविक्षेपाणां नाशः यदा भवति तदानीं समाधिः सुलभतया लभ्यते इति
एनं विषयं यथामति उक्त्वा विरमामि। धन्यवादाः।